श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीवेङ्कटाध्वरिस्वामिने नमः। श्री अग्रमणिमाला स्तोत्रम्। लक्ष्मीचरणराजीव लाक्षालक्षितवक्षसे विश्वसर्गादिलीलाय वेङ्कटब्रह्मणे नमः। लक्ष्मीचरणराजीव लाक्षालक्षितवक्षसे विश्वसर्गादिलीलाय वेङ्कटब्रह्मणे नमः। भजे दुग्धाम्बुधिं यत्र परिष्कर्तुं हरेरुरः कठिनं सुकुमारं च रत्नं प्रादुरभूद्विधा। श्रये शेषाचलमणेः शार्ङ्गिनो हृदयङ्गमाम् अनुकम्पामिवाकम्पाम् अम्बामम्बुजवासिनीं। भजे भुजङ्गशैलेश भुजान्तरपरिष्क्रियां तनयां दुग्धजलधेः दयामिव कृतोदयां। लक्ष्मीवदनलावण्य सुदोदधिकृतोदयः कल्पवृक्षः कटाक्षात्मा काङ्क्षितानि करोतु नः। श्रीनिवासस्य महिषीं श्रेयसेतामुपास्महे यदर्थमेव विदधे यत्नं भूयां समच्युतः। भागधेयं भजेयं तत् फणिशैलकुटुम्बिनः मनीषिणो यदेवाहुः मङ्गलानां च मङ्गलम्। वन्दे सौन्दर्यपर्याप्ति भूमिं कामपि देवताम् अब्जं सहोदरं यस्याः शंसन्त्यब्जशरं सुतम्। दुर्गेयमहिमा सा मां दुग्धाब्धिदुहितावतात् शृङ्गाररससर्वस्वं शेषशैलेश्वरस्य या। विश्वस्य जननीमेव विश्वस्य शरणं वृणे विश्वम्भरसमैश्वर्यां विदुर्यां ब्रह्मवादिनः। त्रायतामायताक्षं तद्दामतामरसालयम् मदागसां प्रतीकारो महतामपि यत्क्षमा। विख्यातविभवा सा मां विष्णुपत्नी विलोकतां विपुलानुत्सवान् यस्या विरिञ्च्याद्या वितन्वते। वाराशीदुहितुस्तस्या वरिवस्यां विदध्महे अनन्यजनसामान्याम् आहुर्यस्या वदान्यताम्। यशस्विनीमुपासीय यदुनाथसधर्मिणीं यमकं कथयन्त्यार्या यत्पदं कल्पशाखिनः। आनन्दमैन्दिराः कुर्युरपाङ्गा यत्प्रसङ्गतः अश्विनी हस्तिसम्पन्ना सम्पदुज्जृम्भते नृणाम्। पवित्रं पद्मनाभस्य कलत्रं तत्पुनातुनः विचित्रं त्रिषु लोकेषु चरित्रं यस्य गीयते। धाम्ना दृश्येय राजीव धाम्ना तेन दयालुना आम्नानं जातु चिद्यस्य नाम्नां ज्ञानैर्युनक्तिनः। अरविन्दवनं वन्दे तदहं यदहर्निशम् प्रीतिपूर्वकमध्यास्ते पीताम्बरकुटुम्बिनी। अभयं भयमित्येतदुभयं सर्वदेहिनां यत्सेवा तदभावाभ्यां तामहं श्रियमाश्रये। वन्दारुरक्षणे दक्षां वन्दे गोविन्दसुन्दरीं यत्प्रसादादृते देवाः सर्वे रक्षितुमक्षमाः। दशस्वप्यवतारेषु देवो यद्रूपसम्प्लवात् साधयामास कार्याणि सतां तस्यै श्रियै नमः। कमलायतनां चित्ते कलये यत्पदाम्बुजं चिरं विबुधसन्मौली चित्रस्तबकभूषितम्। समस्तगुणविस्तार समावेशनिवेशनं वन्देररविन्दनिलयं वरदं परदैवतं। शरणीकरणीयाङ्घ्रिं शश्वत्तापत्रयातुरैः सर्वनिर्वेदशमनीं समस्तजननीं नुमः। दुग्धां दुग्धाम्बुदे पुत्री दुरितापहरां मम शार्ङ्गिनश्चरणाम्भोज शरणागतिसम्पदम्। दुग्धां दुग्धाम्बुधेः पुत्री दुरितापहरा मम
शार्ङ्गिनश्चरणाम्भोज शरणागतिसम्पदम् इति श्रीलक्ष्मीसहस्राग्रमणिमाला स्तोत्रम् श्रीवेङ्कटाध्वरिस्वामिने नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमते रामानुजाय नमः। श्रीमते हयग्रीवाय नमः। श्रीपद्मावती समेत श्रीनिवास परब्रह्मणे नमः।